ॐ कैलासाचलकन्दरालयकरी गौरी उमाशङ्करी कौमारी निगमार्थगोचरकरी ओङ्कारबीजाक्षरी मोक्षद्वारकपाटपाटनकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी शान्ताकारं भुजगशयनं नीलकण्ठं सुरेशं विश्वाधारं स्फटिकसदृशं शुभ्रवर्णं शुभाङ्गं गौरीकान्तं त्रितयनयनं योगिवृद्ध्यानगम्यं वन्दे शम्भुं भवभयहरणं सर्वलोकैकनाथवं गङ्गातरङ्गरमणीयजटाकलापं गौरीनिरन्तरविभूषितवामभागं नारायणप्रियमदङ्गमदापहारं वाराणसीं पुरपतिं भज विश्वनाथं पीठं यस्यां जलधरकलशं लिङ्गम् आकाशमूर्तिं नक्षत्रं पुष्पमाल्यं ग्रहगणकुसुमं नेत्रचन्द्रार्कवह्निं कुक्षौ तु सप्तसागरभुजगिरिशिखरसप्तपातालपादं वेदं वक्त्रं षडाङ्गं दशदिशवदनं दिव्यलिङ्गं नमामि चन्द्रोद्भासितमूर्ध्वजं सुरपतिं पीयूषपात्रं महत् हस्तार्जेर्नदधं सुदिव्यममलं हस्यास्य पङ्केरुहं सूर्येन्द्वाग्निविलोचनं करतलेर्पाशाक्षसूत्राङ्कुशं भुजं बिभ्रतमक्षयं पशुपते मृत्युञ्जयं त्वं भजे मृत्युञ्जयाय रुद्राय नीलकण्ठाय शम्भवे अमृतेशाय देवाय महादेवाय ते नमः। मृत्युञ्जय महारुद्र त्राहि मां शरणागत जन्म मृत्युजरा व्याधि पीडितं कर्मबन्धनैः। ॐ आत्मत्वं गिरिजामती सहचरा प्राणा शरीरं गृहं पूजा ते विषयोगभोगरचना निद्रा समाविस्थिति सञ्चारप्रदयो प्रदक्षिणविधि स्तोत्राणि सर्वा गिरो यद्यत् कर्म करोमि तत्यदखिलं शम्भूतभाराधनम्।